हरिः ओं नमः सर्वेभ्यः। अद्य श्रीमद्भगवद्गीतायाः प्रथमभागस्य 29तमदिनम्। द्वितीयाध्यायस्य 33तमश्लोकः। अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम्। अत्र पदच्छेदः। अवाच्यवादान् च बहून् वदिष्यन्ति तव अहिताः निन्दन्तः तव सामर्थ्यं ततः दुःखतरं नु किम्। तत्र अवाच्यवादांश्च तत्र अनुस्वारागमः पुनः ततः सत्वं पुनः सुत्वं च भवति। ततः परं तव अहिताः तवाहिताः तत्र पुनः सवर्णदीर्घ आदेशः। निन्दन्तस्तव पुनः विसर्गस्य सत्वं सामर्थ्यं ततः तत्र अनुस्वारादेशः। ततो दुःखतरं विसर्गस्य उत्तवे गुणादेशः। पुनः दुःखतरं नु किं तत्र अनुस्वारादेशः। अस्तु, अग्रे पदपरिचयः। अवाच्यवादान्, तत्र अवाच्यवादः इति पुंलिङ्गशब्दः। तत्र वाच्यः वादः वाच्यवादः, न वाच्यवादः इति अवाच्यवादः। कर्मधारयः आदौ ततः परं नै तत्पुरुषसमासः। ततः परम् अत्र अवाच्यवादः इत्यस्य अर्थः वाच्यः वादः नाम यद् वक्तव्यं तद् वाक्यं सः वादः वाच्यवादः इति उच्यते। अवाच्यवादः नाम यद् न वक्तव्यम् अथवा यद् यः वादः न वक्तव्यः तादृशः वादः अवाच्यवादः इति उच्यते। इत्युक्ते वदन अयोग्यवादः इति तत्र अर्थः। पुनः बहून् वदिष्यन्ति, पुनः बहून् इत्येतत् अवाच्यवादान् इत्यस्य विशेषणम्। अहिताः इत्युक्ते न हिताः, नै तत्पुरुषसमासः। शत्रवः इति अर्थः। निन्दन्तः शत्रान्तप्रयोगः। अत्र निन्दनं कुर्वन्तः अथवा दूषयन्तः इति तत्र अर्थः। पुनः तव सामर्थ्यम्, अत्र कुशलता इति अर्थः। पुनः ततः दुःखतरम्, अत्र अतिशयित दुःखम् इति अर्थः। अतिशये तरप्रयोगः। पुनः नु किम्, अत्र नु इत्ययं पुनः दुःखतरं किं नु इति तत्र प्रयोगः स्यात्। So no is just a affix added at the end of the question. अस्तु, अग्रे अन्वयः। अत्र अहिताः तव अहिताः तव शत्रवः बहून् अवाच्यवादान् वदिष्यन्ति। सो यत् सर्वं न वक्तव्यं तत्सर्वं ते वदिष्यन्ति, तादृशान् बहून् वादान् वदिष्यन्ति। अत्र ते वादाः कीदृशाः भवन्ति चेत् यैः तव सामर्थ्यं निन्द्यते तादृशैः अवाच्यवादैः त्वां दूषयन्ति तव शत्रवः इति तत्र अर्थः। अत्र तव सामर्थ्यं ते निन्दनं कुर्वन्ति, तद् निन्दनं कर्तुं ते बहून् अवाच्यवादान् वदिष्यन्ति इति तत्र उच्यते। पुनः ततः दुःखतरं नु किम्। ततः अधिकं दुःखम् अन्यत् किमपि नास्ति इत्यस्मिन् अर्थे ततो दुःखतरं नु किम् इति उच्यते। अत्र किम् इति प्रश्नार्थे नास्ति, अत्र आक्षेपार्थे एव अत्र किं प्रयोगः। ततः दुःखतरं किमपि अस्ति वा इति तत्र तात्पर्यम्। अतः ते सर्वे ये शत्रवः अत्र सन्ति ते एव पुनः भवन्तं निन्दनं कुर्वन्तः बहून् अवक्तव्यवादान् वदिष्यन्ति
ततः दुःखतरं किमपि अन्यत् नास्ति इति तत्र उच्यते। अस्तु, अत्र भाष्यं पश्यामः चेत् अवाच्यवादान् अवक्तव्यवादान् बहून् अनेकप्रकारान् in different ways and वदिष्यन्ति तव अहिताः तव शत्रवः निन्दन्तः कुत्सयन्तः दूषयन्तः तव त्वदीयं सामर्थ्यं। किं दूषयन्तः? त्वदीयं सामर्थ्यं, तव सामर्थ्यं दूषयन्तः। अत्र अस्य सामर्थ्यं किम् अस्ति इत्युक्ते तत्र निवातकवचादियुद्धनिमित्तम्, अत्र निवाचकवचानां कवचैः सह तेन युद्धं कृतं, तादृशं सामर्थ्यमपि ते निन्दनं कुर्वन्तः अनेकप्रकारैः तत्र अवक्तव्यवादान् ते वदिष्यन्ति तव शत्रवः इति। ततः तस्मात् निन्दाप्राप्तेः दुःखात् दुःखतरं नु किं ततः कष्टतरं दुःखं नास्ति इत्यर्थः युद्धे पुनः क्रियमाणे कर्णादिभिः। एतत् पुनः पूर्वपीठिकाक्रमश्लोकस्य। Thank you all for watching this video online. If you have any questions or feedback, you can post them in the comment section below. If you are interested, you can also join these live sessions using the link given in the description. If you like, you can also share this video with others and subscribe to this channel. धन्यवादः। वयं पुनः मिलिष्यामः।